चतुरमतिः हुसेनः। कश्चित् युवनराजः हुसेननामकेन मित्रेण सह वनमार्गेण गच्छन् आसीत्। तस्य पुरतः कश्चित् प्रयाणिकः अपि गच्छन् आसीत्। महाराजः मित्रम् उद्दिश्य, हुसेन, तत्र गच्छतः जनस्य विषये कानिचन विवरणानि दातुं शक्नोति वा इति पृष्टवान्। हुसेनः गच्छन्तं प्रयाणिकं सुसूक्ष्मम् अवलोक्य, प्रभो, सः कश्चित् तक्षकः अस्ति इति उक्तवान्। तस्य नाम किमिति वक्तुं शक्नोति वा भवान् इति पृष्टवान्। प्रायशः तस्य नाम अपि हुसेनः इति मन्ये प्रभो इति उक्तवान् हुसेनः। एवं तर्हि भवान् तम् इतः पूर्वमेव जानाति स्म इति मन्ये इति उक्तवान् महाराजः। नैव प्रभो, एतम् ऐदं प्राथम्येन अद्यैव पश्यन् अस्मि इति उक्तवान् हुसेनः। तर्हि तस्य नाम कथम् उक्तवान् भवान् इति पृष्टवान् राजा आश्चर्येण। यदा भवान् मम नाम उच्चार्य आहूतवान् तदा सः अपि परिवृत्य अत्र दृष्टवान्। अतः तस्य नाम अपि हुसेनः इत्येव स्यात् इति अहम् ऊहां कृतवान् इति उक्तवान् हुसेनः। उत्तमम्, योग्यमुत्तरम् एतत्। परन्तु सः तक्षकः इति भवान् कथं ज्ञातवान् इति पृष्टवान् महाराजः। प्रभो, गमनसमये सः यस्मिन् वृक्षे प्रभूतानि फलपुष्पादीनि भवन्ति तं वृक्षं न पश्यति स्म। यः वृक्षः हलस्य निर्माणार्थं योग्यः, उन्नतः, दृढप्रकाण्डेन सहितः च अस्ति, तं वृक्षमेव पश्यन् गच्छति। एतम् अंशम् अहम् अवलोकितवान् अस्मि। अतः एव एषः तक्षकः एव इति अहं निर्णीतवान् इति उक्तवान् हुसेनः। साधु, योग्यं परिशीलनं भवतः। भवान् अत्यन्तं कुशलः अस्ति। भवतः बुद्धिमत्तायाः परीक्षार्थमेव अपरः कश्चन प्रश्नः। तत्र गच्छन् सः प्रयाणिकः किञ्चित् समयात् पूर्वं किं खादितवान् इति किं भवान् वक्तुं शक्नोति इति पृष्टवान् महाराजः। किञ्चित् समयं यावत् अवलोक्य हुसेनः उक्तवान्, किञ्चित् पूर्वं सः मधुरफलानि वा खादितवान् स्यात् इति। तर्हि एतं विषयं तमेव पृच्छाम इति उक्त्वा महाराजः करताडनं कृत्वा प्रयाणिकम् आहूतवान्। प्रयाणिकः यदा समीपम् आगतः तदा हुसेनं दर्शयित्वा, एतस्य परिचयः अस्ति वा भवतः इति पृष्टवान्। नास्ति इति उक्तवान् प्रयाणिकः। मित्र, इदानीम् अहं प्रश्नत्रयं पृच्छामि, विना संकोचम् उत्तरं दातव्यम् इति उक्तवान् महाराजः। यथा ज्ञापयति देवः इति उक्तवान् यात्रिकः। भवतः नाम किम्? भवतः उद्योगः कः? किञ्चित् समयात् पूर्वं भवान् किं खादितवान् इति पृष्टवान् महाराजः। मम नाम हुसेनः, अहं तक्षकः अस्मि। अर्धघण्टातः पूर्वम् अहं शुद्धं मधु पीतवान् इति उक्तवान् प्रयाणिकः। भवतः उत्तरेभ्यः अहं बहु सन्तुष्टोऽस्मि इति वदन् हस्ते धृतं कङ्कणं निष्कास्य यात्रिकाय दत्तवान् राजा। यात्रिकः तत् स्वीकृत्य सन्तोषेण ततः निर्गतवान्। अनन्तरं महाराजः हुसेनं दृष्ट्वा, सः मधु एव पीतवान् इति भवान् कथं ज्ञातवान् इति आश्चर्येण पृष्टवान्। सः पुनः पुनः ओष्ठं जिह्वया लेढि स्म। द्वित्राः मधुमक्षिकाः तस्य मुखं परितः शब्दं कुर्वत्यः भ्रमन्ति स्म। ताः दूरीकर्तुं प्रयत्नं कुर्वन्तं तम् अहम् अवलोकितवान्। एतद् दृष्ट्वा अहं निर्णीतवान् यत् सः मधुरपदार्थं वा खादितवान् स्यात् इति। एतस्मिन् प्रदेशे मधु अधिकतया लभ्यते इति ज्ञात्वा तेन मधु एव पीतं स्यात् इति अहं चिन्तितवान् इति उक्तवान् हुसेनः।
भवतः परिशीलनाशक्तिः अपूर्वा, भवतः बुद्धिमत्ता अपि अपूर्वा एव इति वदन् हुसेनम् आनन्देन आलिङ्गितवान् महाराजः। कथा समाप्ता।